ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अत्र ईश्वरास्तित्वं साधयति साधयितुमिच्छया न साधयति, किन्तु एवं त्रिविध आत्मानः सन्ति इति सः आत्मा कीदृशः इति तस्य लक्षणं ब्रूते तावदेव। अत्र ईश्वरः अस्ति, द्वितीय आत्मा ईश्वरः। द्वितीय स्टार्टिंग के ನನಗೆ ಆಯಾಸ ಅನಿಸುತ್ತದೆ. ಒನ್ ವೀಕ್ ಅಲ್ಲಿ ಹೇಳ್ತೀನಾ ಐ ಡೋಂಟ್ ನೋ ಅಪ್ಪ, ಸ್ಟಾರ್ಟಿಂಗ್ಗೆ ಆಯಾಸ ಆಗ್ತಾ ಇದೆ ಮಾತಾಡೋದು. ಹೇಗೆ ಮಾತಾಡ್ತೀನಿ ಐ ಡೋಂಟ್ ನೋ. ಸೊ ಈಶ್ವರ ಕೇನಲಿಂಗೇನ ಈಶ್ವರಸ್ಯ ಅಸ್ತಿತ್ವಂ ಜ್ಞಾಯತೆ ತತ್ ಯಥಾಶಾಸ್ತ್ರ ಪ್ರದರ್ಶಿತೇನ ಲಿಂಗೇನ. ತತ್ರ ವಾಕ್ಯೆ ಪಶ್ಚಾತ್ ಅನೇಕ ಪ್ರಾಣಿ ಕರ್ಮ ಫಲೋಪಭೋಗಯೋಗ್ಯ ಅನೇಕ ಅಧಿಷ್ಠಾನವತ್ ಲೋಕ ದೇಹ ನಿರ್ಮಾಣೇನ ಲಿಂಗೇನ ಯಥಾಶಾಸ್ತ್ರ ಪ್ರದರ್ಶಿತೇನ ಅಲ್ಪವಿರಾಮಃ ಕಾಮ ತತ್ರ ಭವೇತ್. ಯಥಾಶಾಸ್ತ್ರ ಪ್ರದರ್ಶಿತೇನ ಇತ್ಯನಂತರಂ ಕಾಮ ಭವೇತ್, ಲಿಂಗೇನ ಇತ್ಯನಂತರಂ ನ. कुतः इति चेत् तत् भाष्यकारस्य शैली विशेषणं विशेष्यानन्तरं लिखन्ति. यथाशास्त्रप्रदर्शितेन लिङ्गेन. अत्र लिङ्गः प्रदर्शितः, अयं लिङ्गः शास्त्रोक्तलिङ्गः न तु लौकिकलिङ्गः. शास्त्रमेव इदं लिङ्गं प्रदर्शयति. ईश्वर अस्तित्वसाधकं लिङ्गमिदम् अथवा ईश्वरलक्षणप्रदर्शकं लिङ्गमिदं शास्त्रमेव उपदिशति, दर्शयति. किं लिङ्गं? लोकदेहनिर्माणेन. निर्माणेन लिङ्गेन इत्युक्ते निर्मापकलिङ्गम्. ईश्वरः निर्माति. किं निर्माति? लोकान् निर्माति, देहान् निर्माति. देहेन तत्तत् लोकं प्राप्य तत्तत् लोके स्थित्वा सुखं वा दुःखं वा अनुभवति. अथवा जीवानाम् अतएव जीवानां स्वकीयकर्मणां फलरूपेण लोकं निर्माति, देहं निर्माति. लोकं न केवलं लोकं देहं, अस्मात् लोकात् लोकान्तरगमनमपि निर्माति. गतिः कथं गच्छेत् जीवः? अत्र अस्मिन् लोके स्थितो जीवः इमं देहं विहाय लोकान्तरं कथं गच्छति? तत् ईश्वरानुग्रहेणैव. ईश्वरः एव नेष्यति. ईश्वर एव जीवान् एकस्मात् लोकात् लोकान्तरम्, एकस्मात् देहात् देहान्तरं कर्मानुगुण्येन नेति. यो नेता स ईश्वरः. लोकान् निर्माति लोकान् कतिविधान्. एको वा लोकः, अनेके द्वौ वा लोकौ अथवा अनेकान् लोकान् निर्माति, अनेकान् देहान् निर्माति. किमर्थम् अनेकलोकान् देहान्? जीवैः आचरितकर्माणि बहूनि सन्ति. अतएव उक्तम् अनेक प्राणिकर्मफल. अनेक प्राणिनः अनेके सन्ति. तेषां कर्मफल उपभोगयोग्य. अनेक प्राणिनः अनेक कर्माणि आचरन्ति. तेषाम् अनेक फलानि अनेक इत्युक्ते बहुविधानि फलानि, परस्पर विरुद्धानि. एकमेव फलं सर्वाण्यपि फलानि एकस्मिन् लोके एकेन शरीरेण अनुभवितुं न शक्यन्ते.
सर्वाणि फलानि एकस्मिन्नेव लोके एकेन देहेन अनुभवितुं न शक्यन्ते। विविधानि कर्माणि सन्ति, तेषां फलानि अपि विविधानि सन्ति। अत एव तदानुगुण्येन इत्युक्ते कर्मफलस्य विविधतानुगुण्येन, वैविध्यानुगुण्येन विविधलोकाः अपेक्षिताः, विविधदेहाः अपेक्षिताः। अत एव अधिष्ठानवत्, अधिष्ठानमित्युक्ते निवासस्थानं, निवासस्थानवत् इत्युक्ते वत् इति तदस्य अस्तीति वत्, तदस्य अस्तीति मतुप् इति मतुप् प्रत्ययः, तदस्य अस्मिन् अस्ति इति मतुप् इति एकः, वत् इत्युक्ते इव इति साम्यं, तद्वत्, तद्वत् इत्युक्ते तत् सादृश्यार्थवत्, सादृश्यार्थबोधकः वत् अन्यत्, तत् सम्बन्धार्थबोधकः वत् अन्यत्। अयं सम्बन्धार्थबोधकः न तु सादृश्यार्थबोधकः। भेदः अवगतः? अत एव अधिष्ठानवत् इत्युक्ते अधिष्ठानं निवासस्थानानि सन्ति अस्य इति। ये लोकाः यत्र अनेककर्मफलोपभोगयोग्य निवासस्थानानि सन्ति, अनेकनिवासस्थानानि सन्ति अनेकलोकेषु, तदानुगुण्येन देहाः अपि सन्ति तथैव। अत एव तादृशलोकदेहनिर्माणेन लिङ्गेन तादृशलोकानां देहानां निर्माणं लिङ्गं भवति। लिङ्गमित्युक्ते को अर्थः? सूचकम्। अनुमानप्रमाणे यथा धूमः अग्नेः सूचकं भवति, एवमेव धूमस्थानं लिङ्गं। धूम एव लिङ्गं। तत्र दृष्टान्ते अग्नेः अस्तित्वनिश्चयाय धूमः लिङ्गं भवति। एवमेव ईश्वरस्य अस्तित्वनिश्चयाय लोकनिर्माणं देहनिर्माणं लिङ्गं भवति। अनेकजीवानाम् अनेककर्मणां विविधफलानाम् अनुभवयोग्यलोकान् देहान् कः निर्मातुं शक्नोति? जीवमात्रः निर्मातुं शक्नोति किम्? न शक्नोति। कुतः? जीवस्य स्वकीय आगामिकर्मफलमेव न जानाति। अधुना अहम् एतत् कर्म करोमि, अस्य कर्मणः किं फलं भवति इति स्वयमेव न जानाति। शास्त्रेणैव वक्तव्यं, ये इदं पापं कर्म मा कुरु, अस्मिन् कृते सति तव दुःखफलं भविष्यति, पापफलं भविष्यति, तस्य फलं दुःखं भोक्तव्यं भविष्यति तव इति। इदं पुण्यकर्म आचर इति शास्त्रमेव ब्रूते। शास्त्रोपदेशेन विना शास्त्रप्रमाणेन विना कथं किं कर्म पुण्यं कर्म, किं पापं कर्म इति स्वयं ज्ञातुं न शक्नोति। तस्य कर्मणः किं फलं भवति एतदपि ज्ञातुं न शक्नोति। तत्फलं कदा भवति एतदपि ज्ञातुं न शक्नोति जीवः एवम् अल्पज्ञः, अल्पशक्तिमान्। यथा एकः जीवः अल्पज्ञः अल्पशक्तिमान्, सर्वे जीवाः अल्पज्ञाः अल्पशक्तिमन्तः एव। अत एव एतादृशदेहं वा लोकान् वा कः निर्मातुं शक्नोति? सर्वज्ञो भवेत्, सर्वशक्तिमान् एव निर्मातुं शक्नोति। यो सर्वज्ञः इत्युक्ते सर्वेषां जीवानां सर्वेषां कर्मणां सर्वेषां फलानि। कस्य कर्मणः कीदृशं फलं कस्मिन् लोके कदा, एते चत्वारः विषयाः। कस्य जीवस्य कस्य कर्मणः फलं कस्मिन् लोके कीदृशं फलं कदा भवति, पञ्चविषयाः। एतान् पञ्चविषयान् जीवः ज्ञातुं शक्नोति किं, कर्तुं शक्नोति?
अत एव ईश्वरः एव सर्वजगतः सृष्टिकर्ता एव एतत् पञ्चविषयान् ज्ञातुं शक्नुयात्, ज्ञातुं कर्तुं च शक्नुयात्। जीवेन न शक्यते कर्तुम्। एवं वेदान्ते सामान्य हिन्दुभिः अपेक्षितं ज्ञानमपि अस्ति प्रस्थानत्रयी भाष्ये। अत एव सामान्य हिन्दूजनेभ्यः अपेक्षितं सामान्यज्ञानमपि अत्र तत्र विकीर्णं दृश्यते। तत् एकत्रीकृत्य सामान्यजनेभ्यः हिन्दूइजं कोर्स् इति कृत्वा तन्माध्यमेन उपदिशेत्। तदेव मया उक्तम्, एतत् सर्वं लिखेत्। साक्षात् शङ्करभाष्ये पठिते सति ते नावगच्छन्ति। तत्र निगूढतत्त्वानि उपदिश्यन्ते। आत्मतत्त्वं ते अवगन्तुं न शक्नुवन्ति। किन्तु जीवस्य गतिः, मरणं, मरणानन्तरं मरणोत्तरगतिः, लोकाः मरणानन्तरं मम किं भवति इति सर्वेषां मरणभयमस्ति। सर्वजीवानां मरणभयमस्ति। अहं कदाचित् म्रियेति सर्वोऽपि अवगच्छति, सर्वोऽपि निश्चितं जानाति। सर्वोऽपि जीवः अहं कदाचित् म्रिये इति सर्वोऽपि जानाति। मरणानन्तरं मम जीवनं कथं भविष्यति इति सर्वेषां कुतूहलोऽपि अस्ति। कुतूहलं नाम जिज्ञासापि अस्ति, भयमप्यस्ति। अहो मम मरणोत्तरकाले किं भविष्यति, मम जीवनं कथं भविष्यति इति। अत एव सर्वेषां जिज्ञासा अस्ति, तस्मिन् विषये हिन्दूमतं किं ब्रूते। हिन्दूमतं किं ब्रूते इत्युक्ते साक्षात् स्पष्टतया अल्पशब्दैः जनाः वक्तुं न शक्नुवन्ति। किन्तु अन्य अब्रहं मतैः एतदेव प्रधानविषयतया गृहीत्वा उच्यते। ते पुनः स्मारयन्ति एकमेव जन्म, मरणानन्तरं त्वं कुत्र भविष्यसि। सर्वेषां मरणोत्तरजीवनभयमस्ति। तद्भयमुपयुज्य ते इतोपि भाययन्ति। अस्माकमेव प्रवादिं वा एकैकपुत्रं वा विश्वसिः तदैव तव स्वर्गं शाश्वतस्वर्गं भवति, शाश्वतस्वर्गे सुखं भवति। नो चेत् शाश्वतनरकमपि कीदृशं नरकमिति, तत्र नरक अग्निः भवति, तत् निरन्तरं दहते तव, तदपि शाश्वतं भवति इति ते भाययन्ति जनान्। तद् एकमेव पुनः वदन्तः विश्वासं कुरु। तत्र तया किमपि उत्तमकार्यं वा सदाचारं वा क्लेशकरं कर्म कर्तव्यं न भवति। विशेषत्यागं वा कर्तुं विशेषत्यागो वा अनपेक्षितः। किन्तु विश्वसिः। अस्माकं प्रवक्तारं वा प्रवादिनं वा, प्रवादी इति कन्नडभाषायाम् उच्यते, प्रवक्ता इति तेलुगुभाषायाम् उच्यते। प्रवादिनम् अस्मत् प्रवादिनं वा एकैकपुत्रं वा विश्वसिः। विश्वासानन्तरं न किञ्चित् कर्तव्यं। ते केवलं तव आगामिजीवनं निश्चितं भवति। आगामिजीवनस्य सुखजीवनं निश्चितं भवति, शाश्वतं तदपि। जनानां मरणभयं, मरणोत्तरजीवनविषये भयं सर्वदा अस्ति। तत् भयम् इतोपि वर्धयन्ति एते पुनः असकृत् ब्रुवन्तः, तत् स्मारयन्तः तेषां भयं वर्धयन्ति। भयं वर्धयित्वा भयस्य परिहारम् अस्मत् मते एव अस्ति, अस्मत् मतं विश्वसिः तव जायते। अन्यसिद्धान्तं हिन्दूसिद्धान्तं वा मा पठिते सति हिन्दूसिद्धान्ते भयं नाशयित्वा किमपि विवेकं वा कर्म वा उपदिशन्ति। सदाचारं सद्गुणान् पालय, सद्गुणान् शिक्षस्व, सदाचारं पालय, सत्कर्माणि कुरु, चिन्ता मा कुरु, तव स्वर्गो भविष्यति। स्वर्गविषये तव चिन्ता मास्तु। उत्तमकर्मसु कृते सति
उत्तमकर्मणि कृते सति तव स्वर्गः सुरक्षितो भविष्यति चिन्ता मास्तु इति हिन्दूधर्मः सदाचारे सत्कर्मकरणे प्रेरयति। स्वर्गभयं तु उत्तमकर्माचरणे प्रेरणार्थमुच्यते। स्वर्गभयं केवलं सदाचाराय उत्तमकर्मणाम् आचरणे उत्तमजीवनस्य जीवने प्रेरकमेव भवति। स्वर्गं प्रेरकं, नरकं भयहेतुः। नरकभयं दर्शयित्वा स्वर्गभयं स्वर्गसुखं स्वर्गप्रलोभनं च कृत्वा उत्तमकर्मसु प्रेरयन्ति। उत्तमजीवनं यथा जीवेत् तथा कुर्वन्ति। एतदर्थमेव अस्मद्धर्मः। प्रधानञ्च ईश्वरः तव सुखं वा दुःखं वा स्वर्गं वा नरकं वा अथवा पुनर्जन्म वा ददाति, अवश्यं ददाति। किन्तु स ईश्वरः स्वकर्मानुगुण्येनैव ददाति। अत एव स्वकर्म एव प्रधानम्। तव अधीने अस्ति। आगामिजन्मनि कथं तव आगामिजन्म सुखकरं वा भवेत् दुःखकरं वा भवेत् एतत् सर्वं तव अधीने अस्ति। अत एव त्वम् एतादृश उत्तमकर्म कुरु इति उत्तमकर्म प्रेरणार्थमेव धर्मः उपदिशति। किन्तु ते आदौ एतादृश हिन्दूसिद्धान्तं न शृणुयात्। अत एव हिन्दूमतं निरन्तरं किं कुर्वन्ति, निन्दन्ति, भृशं निन्दन्ति, अन्यथा च प्रस्तुवन्ति। अन्यथा इत्युक्ते दुष्टत्वेन प्रस्तुवन्ति। बहवः हिन्दूमतं न जानन्त्येव। हिन्दूमतानुसारेण जीवः कः, ईश्वरः कः, मरणं कथं भवति, मरणोत्तरगतिः कीदृशी इति एतत् हिन्दूजनैः सर्वत्र प्रपञ्चे सर्वत्र पुनः पुनः वक्तव्यमासीत्। किन्तु हिन्दूजनाः एकस्मिन् ग्रन्थे कुत्रचिदपि न लिखन्ति, न अन्यस्मै नोपदिशन्ति। यदि कश्चन अन्यमतीयः आयाति उत्साहेन उत्सुकतया जिज्ञासया आयाति चेदपि गच्छतं, तव मतमेव पठ, सर्वाणि मतानि समानानि, तव मतमेव पठ, तव मते अपि तदेव ईश्वरमार्गमस्ति, तदेव स्वर्गमार्गो अस्ति, तत्र उपदिष्टोऽस्ति, तत्र गच्छ, तव मतमेव अनुसर, अन्यस्मिन् मते अस्मत् हिन्दूमतं मा प्रविश, अस्मत् हिन्दूमतं मा प्रविश, तव मते एव तिष्ठ, तव मत साधनमेव आचर इति हैन्दवाः उपदिशन्ति। इक ते मतीयाः किं कुर्वन्ति, हिन्दूमतं दुष्टत्वेन प्रतिपादयन्ति। न केवलं सामान्यतया दुष्टम्, अत्यन्त किमुच्यते घोर, अत्यन्तघोर पापभूयिष्ठ दोषभूयिष्ठत्वेन प्रतिपादयन्ति। तेन तुलनार्थम् अन्यसिद्धान्तो नास्ति, तेषां सिद्धान्तः एव सर्वत्र प्रचार्यते। सर्वत्र तेषां ग्रन्थः, तेषाम् उपदेशः, तेषां ग्रन्थः, तेषाम् उपदेशः, स एव सर्वत्र। अन्यसिद्धान्तं तु हिन्दूमतं तु ते कुत्सिततया प्रतिपादयन्ति। अत एव बहवो न जानन्ति हिन्दूमतं किं ब्रूते इति। तर्हि हैन्दवाः हिन्दूगुरवः किं ब्रुवन्ति, यदि केचन आयान्ति अस्मद्मतम् एवमस्ति, भयमेव प्रधानं, भयप्रधानम् अस्मद्मतं, भयं दर्शयित्वा स्वर्गं प्रलोभ्य स्वर्गप्रलोभनं दर्शयित्वा च ते विश्वासं कुरु इत्येव वदन्ति। कर्माचरणे उत्तमप्रेरणा नास्ति। एतादृश अस्माकं ते भयमपि असकृत् दर्शयन्ति, विश्वासस्य दृढीकरणायैव भयं तत्र। आदौ भयात् स्वमते प्रवेशयन्ति, भयं नरकभयं प्रदर्श्य स्वमते प्रवेशयन्ति। प्रवेशानन्तरमपि तस्मिन् मते तिष्ठेत् न वा तेषां सन्देहः।
कदाचित् अनन्तरं तं मतं परित्यजेत् तद्भयात् किं कुर्वन्ति पुनः पुनः तत् नरकभयं प्रदर्शयन्त्येव मार्गान्तरं साधनान्तरं मतान्तरं नास्ति मतान्तरम् अस्ति चेत् हिन्दूमतवत् तत्सर्वं तु दुष्टमतमेव इति तत्र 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 नरकभयात् रक्षणाय उपायो नास्ति हिन्दूमते हिन्दूमतमेव नरकमार्गः ते ते देवोपदिष्टमार्गो नास्ति हिन्दूमतं देवोपदिष्टमार्गो न भवति सैतानुपदिष्टमार्गः इति कथयन्तः तमेव दृढीकुर्वन्ति पुनः पुनः तमेव असकृत् वदन्तः तमेव अभ्यासयन्ति दृढीकुर्वन्ति यदि तादृशाः हिन्दूगुरुम् आश्रयति चेत् कदाचित् उपगच्छति चेत् अस्मद्गुरवोऽपि हिन्दूधर्मं केवलं ज्ञानार्थमपि नोपदिशन्ति ज्ञानं प्राप्य तुलयेत् तेषां मतं किं ब्रूते अस्मत् मतं किं ब्रूते उभयोः तुलनेन भेदम् अवगच्छेत् खलु तुलनार्थमपि ज्ञानं न ददति त्वम् अस्मत् हिन्दूमतस्य अध्ययने प्रयत्नं मा कुरु तव मतमेव अध्ययनं कुरु तव मतमेव पठ तव मते एव तिष्ठ अस्मन्मतं मा प्रविश इति उपदिशन्ति अत एव ते तत्रैव स्थित्वा भयात् प्रेरिताः विश्वासे तिष्ठन्ति अन्यमतान् हिन्दूधर्मं च द्विषन्ति भयं विश्वासः द्वेषः एतत्त्रयमेव तेषां सिद्धान्तः नरकभयं तेषां मते विश्वासस्य अङ्गीकारः युक्तिविरुद्धविश्वासस्यापि अङ्गीकारः न तु विश्वासः अङ्गीकारः एव युक्तिविरुद्धविश्वासस्यापि अङ्गीकारः तस्य दृढीकरणाय पुनः पुनः नरकभयं दर्शयन्ति अन्यमतस्य द्वेषमुपदिशन्ति तेन द्वेषेण भयेन च प्रेरिताः तस्मिन्नेव विश्वासे तिष्ठन्ति अयमेव तेषां मार्गः सर्वत्र प्रचार्यते न केवलं ते विश्वस्यन्ति हिन्दूमतजनानपि स्वमतभ्रष्टान् कृत्वा स्वमते प्रवेशयितुमिच्छन्ति किमर्थं तदेव अस्मत् मतं हिन्दूमत सनातनधर्मस्तु दुष्टः दोषभूयिष्टः भूतप्रेतनिर्मितः प्रेतनिर्मितमतोऽयमिति प्रेतनिर्मितमतमिदमिति उपदिश्य तेषामेव दैवप्रोक्तमतम् इति जनान् तत्र नेष्यन्ति तत्र भयं विश्वासः द्वेषः न केवलं ते विश्वस्यन्ति जीवन्ति अन्यानपि तथैव नाशयितुमिच्छन्ति तर्हि हैन्दवाः किं कुर्वन्ति अस्माकम् उपदेशः सर्वेषां न भवति सर्वेषु mateषु स एव उपदेशः हिन्दूमते यो उपदेशः अस्ति तदेव साधनं तत्रापि अस्ति सर्वाणि मतानि समानानि सर्वेषु mateषु स एव उपदेशः अस्ति अत एव ते हैन्दवेतराः स्वमतेषु एव तिष्ठेयुः अस्मत् मते न प्रवेशेयुः अस्मत् मतं न जानीयुः इति दृढाग्रहेण उपदिशन्ति अस्मद्गुरवः अयमेव आपदः इयमेव महती आपत्तिः कस्य सर्वमनुष्यसमाजस्य दुःखकरमार्गः अयं यत् हैन्दवाः स्वमतम् अन्येभ्यो नोपदेशन्ति उपदेष्टुं नेच्छन्ति
ఆగత సముపాగత జిజ్ఞాసూనపి నిరాకుర్వంతి. సముపాగత జిజ్ఞాసూనపి నిరాకృత్య స్వమతే ఏవ ప్రతిష్టాపయంతి. ద్వేషమతే భయమతే ఏవ ప్రతిష్టాపయంతి. ద్వయం కుర్వంతి. తాన్ అన్యమతీయాన్ సముపాగతాన్ అన్యమతీయాన్ నిరుత్సాహయంతి. హిందూమతస్య జ్ఞానప్రాప్తయే నిరుత్సాహయంతి. స్వమతే ఏవ ప్రతిష్టాపయంతి. హైందవేభ్యः కిముపదిశంతి? సర్వేషు మతేషు అయమేవ హిందూధర్మः ఏవ అస్తి ఇతి ఉపదిశంతి. హిందూధర్మ కర్మానుగుణ్యేన లోకప్రాప్తిः ఇతి యదుచ్యతే ఏతదేవ సర్వమతేషు అస్తి. అయమేవ ఉపదేశः సర్వమతేషు అస్తి ఇతి అస్మాన్ ఉపదిశంతి. ఉభయతాపి లోకాయ అనిష్టం కుర్వంతి. లోకస్య అనిష్టం కుర్వంతి. అస్మత్ గురూణాం ఉపదేశः. లోక ఇత్యుక్తే సర్వమనుష్య సమాజ. లోక ఇత్యుక్తే మనుష్య సమాజ. సర్వలోకస్య సర్వమనుష్య సమాజస్య అనిష్టమేవ చింతయంతి కుర్వంతి. అనిష్టం ఉద్దేశపూర్వకం న చింతయంతి. స్వమనసి తథా అభిప్రాయో నాస్తి. అభిప్రాయపూర్వకం న చింతయంతి అనిష్టం. కింటు భ్రమ ఉపదిశంతి. తేన తస్య ఫలం కిం భవతి? లోకనాశः ఏవ భవతి. అస్మత్ హైందవాः అపి భ్రమే తిష్టन्ति, ते अपि భ్రమే తిష్టन्ति. అత ఏవ సర్వేపి జనాः భ్రమమాత్రే తిష్టन्ति. వాస్తవికధర్మాత్ భ్రష్టా భవంతి, వంచితా భవంతి. వాస్తవిక హిందూధర్మాత్ వంచితా భవంతి. అత ఏవ కిం కార్యం? అస్మద్ధర్మః సర్వేభ్యో ఉపదిశేత్. ఆదౌ సర్వమతాని సమానాని ఏకరూపాణి. సర్వత్ర అయమేవ ఉపదేశः అస్తి ఇతి ఆదౌ ఇమం భ్రమం పరిత్యజేత్. అత్ర పశ్య లింగం ఈశ్వరలింగం కిం? తేషాం ఈశ్వరలింగం కిం? విశ్వాస ఏవ లింగం. ఈశ్వర ఏవ జగత్ సృష్టవాన్ తావదేవ. జీవాన్ సృజతి, స్వర్గనరకౌ సృజతి. సమయో జాతః, సమాపయామి. స్వర్గనరకౌ సృజతి, భయం సృజతి, ప్రవాదినం ప్రేషయతి. తదేవ కరోతి ఈశ్వరకర్మ. ప్రవాదినం ప్రేషయతి, జనాని ఇతోపి భాయయతి, స్వమతే ఏవ ప్రతిష్టాపయతి, హిందూమతం నిందయతి, ద్వేష్టి చ. జనైరపి ద్వేషయతి, జనైరపి హిందూమతం ద్వేషయతి. ఇదమేవ తేషాం ఈశ్వరస్య లింగం. ఏవం కిల? అస్మదీశ్వరస్య లింగం పశ్య కథం అన్యదస్తి. అస్తు, శాస్త్రోక్తలింగం అభూత్. ఇక లౌకికలింగమస్తి. పురప్రాసాదాదినిర్మాణలింగేన తద్విషయ కౌశలజ్ఞానవాన్ తత్కర్త ఇతి పురప్రాసాదం ఎతత్ శ్వో వక్ష్యామి. యత పురం వా ప్రాసాదం వా నమ తక్షః నిర్మాతి, తథా ఈశ్వరः జగదపి నిర్మాతి ఇతి జగన్నిర్మాణలింగేన. తత్ కేవలం లౌకిక అనుమానవత్ వదతి. లౌకిక అనుమానం కథమితి తత్సర్వం శ్వో వక్ష్యామి. అస్తు, సమయో జాతः. అద్య సమయः కించిత్ న్యూనः ఆసీత్. ఆదౌ ఆరంభः एव కించిత్ విలంబేన కృతः ఇతి. అస్తు, ఓం శాంతి శాంతి శాంతి.